प्रथमः पाठः वन्दे भारतमातरम्। अम्ब वयं विभिन्नेषु कार्यक्रमेषु आकाशवाण्यां शालायां च वन्दे मातरम् इति गीतं बहुत्र शृणुमः, किन्तु अस्य अर्थं न जानीमः। माता, अस्य कः अर्थः? इदं गीतं कः लिखितवान् इत्यपि मम जिज्ञासा अस्ति। वत्सौ महान् देशभक्तः बङ्किमचन्द्रः चट्टोपाध्यायः 200-1800 वर्षे आनन्दमठः इति नामकम् उपन्यासं लिखितवान्। वन्दे मातरम् इति गीतं तस्मिन्नेव उपन्यासे वर्तते। वन्दे मातरम् इत्यस्य अर्थः अस्ति यत् अहं मातुः वन्दनं करोमि इति। माता, इदं गीतं कस्यां भाषायाम् अस्ति? माता, अस्मिन् गीते वर्ण्यः विषयः कः अस्ति? पुत्री, एतत् गीतं संस्कृतं बङ्गला इति च भाषाद्वये वर्तते। पुत्र, अस्मिन् गीते भारतमातुः स्वरूपस्य रम्यं वर्णनमस्ति।